ஸ்ரீமன் நாராயணீயம் தசக்கம் பதினேழு துருவ சரித்தம் துருவனின் வரலாறு श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरितिभर्तृरणाधृता सा त्वामेव नित्यमगतिः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुव किल सुनीतिसुतो दिरो आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहितेऽपितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः सगतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा माणीनिरेद्य नगरात् किल पञ्चवर्षक सन्दृष्ट नारदनिवेदितमन्त्रमार्गः

तावत्तपो दिगन्ते देवार्तितस्त्वमुदयत् करुणाद्रचेताः त्वद्रूपचिद्रसनिलेन मतेः पुरस्तात् आविर्बभूवित विभो प्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रूप रसायने ते तुष्टुषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तथादरेण तावद् विबोध प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरम् ध्रुवपदम् विनिवृत्तिहीनम् इत्योचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतक रेमे चिरम्भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारक देवनिखते पुनरुत्तमेऽस्मिन् यक्षै स युद्ध निरतो विरतो मनुक्त्या शान्त्या प्रसन्न हृदया त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातो मात्रा समं ध्रुवपदे मुदितो यमास्ते एवं स्वभृत्य जनपालनलोलदित्वं वातालयादिपनिरुन्दि ममामयौगान् श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्दा